CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। दशमः पृष्ठः द्वितीयः पाठः। अस्मिन् पृष्ठे उपरितः वामकोणे एकं QR कोड् अस्ति। QR कोड् मध्ये पाठस्य विषये अतिरिक्तसामग्रीं प्राप्तुं शक्नुमः। अस्मिन् पृष्ठे पर्वतीयक्षेत्रे अतिवृष्टिः दृश्यमस्ति। आकाशे घनमेघाः सन्ति। वर्षाबिन्दवः भूमौ पतन्ति। एका नदी जलपूरिता अस्ति। नद्याः एकस्मिन् पार्श्वे एकः पर्वतारोही एकस्याः शिलायाः उपरि उपविशति। अपरपार्श्वे चत्वारः पर्वतारोहिणः उत्थाय तिष्ठन्ति। तेषु त्रयः युवकाः सन्ति। एका युवती च अस्ति। सर्वेषां पर्वतारोहिणां पृष्ठभागे यात्रास्यूताः सन्ति। पाठस्य नाम अल्पानामपि वस्तूनां संहति कार्यसाधिका। कानिचन मित्राणि विद्यालयस्य ग्रीष्मावकाशे पुण्यक्षेत्रदर्शनाय देवभूमिम् उत्तराखण्डम् अगच्छन्। तदानीं वर्षारम्भकालः आसीत्। सर्वेपि गौरीकुण्डनामकं स्थानं प्राप्तवन्तः। यदा ते श्रीकेदारक्षेत्रम् आरोहन्तः आसन् तदा लक्ष्यप्राप्तेः पूर्वं वेगेन वृष्टिः आरब्धा। सहसा सर्वत्र अन्धकारः प्रसृतः। नद्याः तीव्रजलवेगेन सेतुः भग्नः। पर्वतस्य स्खलनं सञ्जातम्। सर्वेपि उच्चस्वरेण अक्रन्दन् ईश्वरं प्रार्थयन्त च हे भगवन् रक्ष अस्मान् रक्ष इति। सर्वेषाम् अधैर्यं दृष्ट्वा नायकः सुधीरः सर्वान् सान्त्वयन् प्रेरयन् च अवदत्। नायकः अयि भोः मित्राणि, अस्मिन् विपत्काले वयं धैर्यम् अवलम्ब्य कमपि उपायं चिन्तयामः। दिनेशः वदति। कोष्ठकमध्ये सविषादम्। अरे भ्रातः, किं वदसि? अस्माकं मृत्युः एव सन्निकटे अस्ति। एवं चेत् कथम् उपायः चिन्तनीयः? नायकः वदति। मित्र, विषादं मा कुरु। यदा वृष्टिः शान्ता वातावरणं च स्वच्छं भविष्यति तदा वयं सम्भूय सेतुं मार्गं च निर्माय पुनः स्वलक्ष्यं प्रति गमिष्यामः। पृष्ठसङ्ख्या 11। अस्मिन् पृष्ठे पर्वतारोहणस्य दृश्यम् अस्ति। चित्रे प्रायः 15 जनाः सन्ति। तेषु केचन पुरुषाः काश्चन महिलाः च सन्ति। पर्वतारोहणं कुर्वन्ति। आकाशः मेघाच्छन्नः अस्ति। बहुवृष्टिः अपि चलति। जनानां पृष्ठे स्यूतः हस्ते दण्डः च अस्ति। सुरेशः वदति। एतस्यां स्थितौ वयं किम् एतत् अत्यन्तं दुःसाध्यम् असम्भवं च कार्यं कर्तुं शक्नुमः? नायकः उत्तरं ददाति। प्रियमित्राणि, वयम् आत्मविश्वासबलेन इदम् असम्भवम् अपि कार्यं सम्भूय अवश्यं साधयितुं शक्नुमः। तेन अस्माकं लक्ष्यप्राप्तिः प्राणरक्षा चापि भविष्यति। कपिलः पृच्छति। किम् इदं सम्भवति? नायकः वदति। नूनं सम्भवति मित्र। अस्मिन् प्रसङ्गे अहं हितोपदेशस्य एकां कथां श्रावयामि। सर्वेपि कोष्ठकमध्ये उत्कण्ठया। का कथा? वद मित्र, वद। नायकः वदति। सावधानं शृण्वन्तु। पृष्ठसङ्ख्या 12। अस्मिन् पृष्ठे दक्षिणतः उपरि भागे षड्कपोताः उड्डीयन्ते। वामभागे
एकः स्थूलवृक्षः अस्ति। तस्य पृष्ठतः निगूह्य एकः पुरुषः पुरतः पश्यति। पृष्ठस्य अधोभागे वृक्षस्य समीपे एका नदी वहति। नद्याः तीरे केचन कपोताः जालबद्धाः सन्ति। वृक्षस्य पृष्ठतः सः एव पुरुषः निगूह्य तान् कपोतान् आनन्देन पश्यति। अस्ति गोदावरीतीरे एको विशालः शाल्मलीतरुः। तत्र प्रतिदिनं दूरदेशात् पक्षिणः आगत्य निवसन्ति स्म। अथ कदाचित् तत्र कश्चित् व्याधस्तण्डुलकणान् विकीर्य जालं विस्तीर्य च प्रच्छन्नो भूत्वा स्थितः। तस्मिन्नेव काले चित्रग्रीवनामा कपोतराजः सपरिवारः आकाशमार्गे गच्छति। तस्मिन्नेव काले चित्रग्रीवनामा कपोतराजः सपरिवारः आकाशमार्गे गच्छति स्म। केचन कपोताः वनमध्ये तण्डुलकणान् अवलोक्य लोभाकृष्टाः अभवन्। ततो चित्रग्रीवः तण्डुलकणलुब्धान् कपोतान् अवदत्, कुतो अत्र निर्जने वने तण्डुलकणानां सम्भवः? तद्निरूप्यताम्। कश्चिद् व्याधो अत्र भवेत्। सर्वथा अविचारितं कर्म न कर्तव्यम्। एतद् वचनं श्रुत्वा कश्चित् कपोतः सदर्पम् अवदत्, आह, किमर्थम् एवम् उच्यते? अत्र एकः श्लोकः अस्ति। वृद्धानां वचनं ग्राह्यम् आपत्काले ह्युपस्थिते सर्वत्रैवं विचारेतु भोजनेऽप्यप्रवर्तनम्। तस्य वचनं श्रुत्वा चित्रग्रीवस्य च अवज्ञां कृत्वा सर्वे कपोताः भूमौ अवतीर्य तण्डुलकणान् भोक्तुं प्रवृत्ताः। अनन्तरं ते सर्वे तेन जालेन बद्धाः अभवन्। ततो यस्य वचनात् कपोतास्तत्र बद्धास्तं सर्वे तिरस्कुर्वन्ति स्म। इदं दृष्ट्वा चित्रग्रीवः अवदत्, अयम् अस्य दोषो न। अनागतविपत्तिं को वा ज्ञातुं समर्थः? अतो अस्मिन् विपत्काले अस्माभिः अस्य तिरस्कारम् अकृत्वा कश्चन उपायश्चिन्तनीयः। यतो हि विपत्काले विस्मयः एव का पुरुषलक्षणम्। सत्पुरुषाणां लक्षणं तु अत्र एकः श्लोकः अस्ति। विपदि धैर्यमथाभ्युदये क्षमा सदसि वाक्पटुता युधि विक्रमः यशसि चाभिरुचिर्व्यसनं श्रुतौ प्रकृतिसिद्धमिदं हि महात्मनाम्। पृष्ठसङ्ख्या 13। अस्मिन् पृष्ठे दक्षिणतः उपरि भागे स एव वृक्षः, सा एव नदी, नद्याः तीरे स एव पुरुषः उपरि आकाशं पश्यति। आकाशे पक्षिणः मिलित्वा जालम् आदाय उड्डीयन्ते। पृष्ठस्य अधोभागे एकस्मिन् पाषाणमये प्रदेशे कपोताः भूमौ सन्ति। कपोतैः सह अनेके मूषकाः अपि सन्ति। ते दन्तैः जालच्छेदं कुर्वन्ति। तस्मिन् स्थाने केचन लघुवृक्षाः गुल्माः च अपि सन्ति। अतोऽधुना अस्माभिः धैर्यम् अवलम्ब्य प्रतीकारश्चिन्तयताम्। प्रियमित्राणि, लघूनामपि वस्तूनां संहतिकार्यसाधिका भवति इति नीतिवचनं लोकसिद्धम्। अतः अस्माभिः सर्वैः एकचित्तीभूय जालम् आदाय उड्डीयताम्। एवं विचार्य सर्वे पक्षिणः जालम् आदाय उत्पतिताः। एवं विचार्य सर्वे पक्षिणः जालम् आदाय उत्पतिताः। अनन्तरं स व्याधः सुदूरात् जालापहारकान् तान् अवलोक्य पश्चात् अधावत्। परं तस्य दृष्टिपथात्
दूरं गतेषु पक्षिषु स व्याधो निवृत्तः। अथ व्याधं निवृत्तं दृष्ट्वा कपोताः उक्तवन्तः, स्वामिन्, किमिदानीं कर्तुम् उचितम्? चित्रग्रीव उवाच, प्रिये कपोताः, अस्माकं मित्रं हिरण्यको नाम मूषकराजः गण्डकीतीरे चित्रवने निवसति। सोऽस्माकं पाशान् दन्तबलेन छेत्स्यति। एतत् आलोच्य सर्वे हिरण्यकस्य विवरसमीपं गताः। हिरण्यकश्च सर्वदा अनिष्टशङ्कया शतद्वारं विवरं कृत्वा निवसति। ततो हिरण्यकः कपोतानाम् अवपातभयात् चकितस्तूष्णीं स्थितः। चित्रग्रीव उवाच, सखे हिरण्यक, किमस्माभिः सह न सम्भाषसे? ततो हिरण्यकः कपोतानाम् अवपातभयात् चकितस्तूष्णीं स्थितः। चित्रग्रीव उवाच, सखे हिरण्यक, किमस्माभिः सह न सम्भाषसे? ततो हिरण्यकस्तद्वचनं प्रत्यभिज्ञाय आनन्देन त्वरया बहिः निर्सित्य अब्रवीत्, आहा, पुण्यवान् अस्मि, मम प्रियसुहृत् चित्रग्रीवः समायातः। पृष्ठसङ्ख्या 14। अस्मिन् पृष्ठे पर्वतस्य दृश्यमस्ति। मार्गः भग्नकाष्ठैः पाषाणखण्डैः च अवरुद्धः अस्ति। केचन जनाः मिलित्वा मार्गे पतितां वृक्षान् पाषाणानि च मार्गात् निष्कासयन्ति। तेषु केचन पुरुषाः काश्चन महिलाः च सन्ति। आकाशे मेघाः न्यूनाः सन्ति। पाशबद्धान् कपोतान् दृष्ट्वा स विस्मयं क्षणं स्थित्वा अवदत्, सखे, किमेतत्? चित्रग्रीवो अवदत्, सखे, एतदस्माकं विचारहीनतायाः फलम्। तच्छ्रुत्वा हिरण्यकः चित्रग्रीवस्य बन्धनं छेत्तुं सत्वरम् उपसर्पति। तदा चित्रग्रीवो अवदत्, मित्र, मामा एवं पूर्वं मदाश्रितानाम् एतेषां पाशान् छिनत्तु, पश्चात् मम। एतत् आकर्ण्य हिरण्यकः प्रहृष्टमनः पुलकितः सन् अब्रवीत्, साधु मित्र, साधु। अनेन आश्रितवात्सल्येन त्वं त्रैलोक्यस्यापि स्वामित्वं प्राप्तुं योग्योऽसि। ततो हिरण्यकः स्वमित्रैः सह सर्वेषां कपोतानां बन्धनानि छिनत्ति स्म। सर्वे कपोताः पाशविमुक्ताः अभवन्। सहर्षं पुनः उड्डीय आकाशमार्गेण गच्छन्तः सर्वे कपोताः राजानं चित्रग्रीवं प्रशंसन्ति। भवतः नीतिशिक्षया नायकधर्मेण च वयं सर्वे सुरक्षिताः, धन्याः वयम्। कथां श्रावयित्वा नायकः सर्वान् सम्बोधयति, मित्राणि, आपद्ग्रस्ताः कपोताः बुद्धिबलेन सङ्घटनसामर्थ्येन च आत्मसंरक्षणं कृतवन्तः। तर्हि किमर्थं वयं सङ्घटिताः भूत्वा आत्मसंरक्षणं कर्तुं न शक्नुमः? नायकस्य प्रेरकवचनैः उत्साहिताः सर्वेपि भयं, शोकं, सन्देहं च विहाय सेतुनिर्माणकार्ये संलग्नाः जाताः। भगीरथप्रयत्नैः सेतुनिर्माणं कृत्वा तैः स्वीयप्राणाः, अन्येषां च प्राणाः संरक्षिताः। पृष्ठसङ्ख्या 15। अस्मिन् पृष्ठे 5 स्तम्भाः सन्ति। प्रथमस्तम्भस्य शीर्षकं शब्दः, द्वितीयस्तम्भः अर्थः, तृतीयस्तम्भः हिन्दी, चतुर्थस्तम्भः इंग्लिश, पञ्चस्तम्भः मातृभाषया अर्थं लिखत। वयं शब्दार्थान् जानीमः। शब्दः भग्नः, अर्थः नष्टः, हिंदी टूट गया,
इंग्लिश ब्रोक डाउन। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः अक्रन्दन्, अर्थः रुदन्ति स्म। हिंदी रोए। इंग्लिश दे क्राइड। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः सविषादम्, अर्थः चिंतापूर्वकम्। हिंदी विषादपूर्वक। इंग्लिश विथ सैडनेस। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः संभूय, अर्थः मिलित्वा। हिंदी मिलकर। इंग्लिश टुगेदर। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः तरुः, अर्थः वृक्षः। हिंदी पेड़। इंग्लिश ट्री। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः व्याधः, अर्थः लुब्धकः। हिंदी व्याध। इंग्लिश हंटर। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः तंडुलकणान्, अर्थः तंडुल लवान। हिंदी चावल के दानों को। इंग्लिश राइस ग्रेन्स। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः विकीर्य, अर्थः विकीर्णं कृत्वा। हिंदी बिखेर कर। इंग्लिश हैविंग स्कैटर्ड। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः विस्तीर्य, अर्थः विस्तृतं विस्तरणं कृत्वा। हिंदी फैलाकर। इंग्लिश हैविंग स्प्रेड। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः प्रच्छन्नः, अर्थः गुप्तः। हिंदी छिपा हुआ। इंग्लिश स्टूड सीक्रेटली। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः चित्रग्रीवनामा, अर्थः चित्रग्रीवः नाम यस्य। हिंदी चित्रग्रीवनामका। इंग्लिश नेम्ड चित्रग्रीवा। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः प्रतीकारः, अर्थः प्रतिविधानम्। हिंदी उपाय। इंग्लिश रेमेडी। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः अविचारितम्, अर्थः अचिंतितम्। हिंदी चिंतन किए बिना। इंग्लिश नॉट थॉट ऑफ। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः अवतीर्य, अर्थः अवतरणं कृत्वा। कोष्ठक मध्ये नीचे ही आगत्य। हिंदी उतरकर। इंग्लिश हैविंग डिसेंडेड। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः अवलोक्य, अर्थः दृष्ट्वा। हिंदी देखकर। इंग्लिश हैविंग सीन। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः अप्रवर्तनम्, अर्थः अप्रवृत्तिः। हिंदी न लगना, प्रवृत्त न होना। इंग्लिश नो इंक्लिनेशन। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः प्रवृत्ताः, अर्थः निरताः। हिंदी लगे हुए। इंग्लिश एंगेज्ड, engrossed। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः अवलंब्य, अर्थः आश्रित्य। हिंदी आश्रित होकर। इंग्लिश हैविंग डिपेंडेड ऑन। मातृभाषया अर्थं लिखत रिक्तस्थानम्। शब्दः एकचित्ती भूय, अर्थः एक मनसा। हिंदी एक चित्त होकर। इंग्लिश विद यूनाइटेड माइंड। मातृभाषया अर्थं लिखत रिक्तस्थानम्।
शब्दः का पुरुषलक्षणम् अर्थः कुत्सित पुरुषाणां चिह्नम् हिंदी कायर पुरुषों का लक्षण इंग्लिश साइन ऑफ अ कावर्ड मातृभाषया अर्थं लिखत रिक्तस्थानं पृष्ठसङ्ख्या 16 अस्मिन् पृष्ठे सा एव स्तम्भाः सन्ति शब्दः तिरस्कुर्वन्ति अर्थः अनादरं कुर्वन्ति हिंदी तिरस्कार करते हैं इंग्लिश रिजेक्ट मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः विस्मयः अर्थः आश्चर्यं हिंदी आश्चर्य इंग्लिश अमेजमेंट मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः विक्रमः अर्थः अतिपराक्रमः हिंदी अत्यधिक शक्तियुक्त इंग्लिश वेलर मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः उत्पतिताः अर्थः उड्डयनं कृतवन्तः हिंदी उड़ गए इंग्लिश फ्ली अवे मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः चिन्त्यताम् अर्थः चिंतनीयः हिंदी चिंतन करना चाहिए सोचिए इंग्लिश शुड बी थॉट मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः आलोच्य अर्थः विचार्य हिंदी अच्छी तरह विचार कर इंग्लिश हैविंग एनालाइज्ड मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः पाषाण अर्थः बंधनानि हिंदी बंधनों को इंग्लिश कैप्टिविटी मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः प्रत्यभिज्ञाय अर्थः ज्ञात्वा हिंदी जानकर समझकर इंग्लिश हैविंग रिकग्नाइज्ड मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः त्वरया अर्थः शीघ्रं हिंदी शीघ्र इंग्लिश हरिडली क्विकली मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः निःसृत्य अर्थः निर्गत्य हिंदी निकलकर इंग्लिश कमिंग आउट मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः मे अर्थः मम हिंदी मेरा इंग्लिश माइन मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः छिनत्तु अर्थः छेदनं कुरु हिंदी काट दे इंग्लिश इन ब्रैकेट यू कट मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः आकर्ण्य अर्थः श्रुत्वा हिंदी सुनकर इंग्लिश हैविंग हर्ड मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः प्रहृष्टमनाः अर्थः आनंदितमनाः हिंदी प्रसन्न मन वाला इंग्लिश ग्लीफुल इन ब्रैकेट पर्सन मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः पुलकितः अर्थः रोमांचितः हिंदी प्रफुल्लित होकर इंग्लिश एक्साइटेड मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः सत्वरम् अर्थः त्वरया सह हिंदी अतिशीघ्र इंग्लिश क्विकली मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः उपसर्पति अर्थः समीपम आगच्छति हिंदी निकट आता है इंग्लिश अप्रोचेज नियर मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः आश्रितवात्सल्येन अर्थः
शरणम आगतानां कृते स्नेह भावेन। हिंदी, शरण में आए हुए के प्रति प्रेम से। इंग्लिश, अफेक्शन टुवर्ड्स पीपल हु हैव टेकन शेल्टर। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः आशंक्य। अर्थः शंकां कृत्वा। हिंदी, शंका करके। इंग्लिश, हैविंग डाउटेड। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अवज्ञा। अर्थः तिरस्कारः। हिंदी, निंदा। इंग्लिश, डिसरिस्पेक्ट। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। पृष्ठ संख्या 17। अत्र इदम् अवधेयम्। ल्यप् प्रत्ययः। यत्र एकस्याः क्रियायाः समाप्तेः अनन्तरम् उत्तरक्रिया भवति तत्र पूर्वकालिके क्रियाव्यवहारे धातुः त्वा प्रत्ययः भवति। तत्रैव यदि धातुः पूर्वं किमपि उपसर्गादादिपदं भवति तर्हि त्वा प्रत्ययस्थाने ल्यप् भवति। ल्यप् प्रत्यये य मात्रम् अवशिष्यते। त्वा ल्यप् प्रत्यन्तानि पदानि अव्यानि भवन्ति। अस्य वाक्येषु प्रयोगः त्वा प्रत्ययवत् भवति। यथा तण्डुलकणान् अवलोक्य। कोष्ठकमध्ये अव धन लोक धन ल्यप् कपोतान् प्रति याः। धैर्यम् अवलम्ब्य। कोष्ठकमध्ये अव धन लम्ब धन ल्यप् प्रतीकारः चिन्त्यताम्। विसर्गसन्धिः। यत्र विसर्गात् परं चकारः अथवा छकारः भवति तत्र विसर्गस्य स्थाने शकारः भवति। यथा कः धनचित् कश्चित्। प्रतीकारः धन चिन्त्यताम्। प्रतीकारश्चिन्त्यताम्। देवदत्तः धनच्छलेन देवदत्तश्छलेन। यत्र विसर्गात् परं तकारः अथवा थकारः भवति तत्र विसर्गस्य स्थाने सकारः भवति। यथा चकितः धन तूष्णीम् चकितस्तूष्णीम्। नीतिः धन तावत् नीतिस्तावत्। यदि विसर्गात् पूर्वम् अकारः परं च वर्गस्य तृतीयवर्णः चतुर्थवर्णः पञ्चमवर्णः तथा ह य व र ल इत्येतेषु कोऽपि वर्णः भवति तर्हि अकारस्य विसर्गस्य च कोष्ठकमध्ये अः स्थाने ओकारो भवति। यथा हिरण्यकः धन नाम हिरण्यको नाम। ततः धन हिरण्यकः ततो हिरण्यकः। व्याधः धन निवृत्तः व्याधो निवृत्तः। यदि विसर्गात् पूर्वं पश्चात् च अकारः भवति तत्र पूर्वतनस्य अकारस्य स्थाने विसर्गस्य च कोष्ठकमध्ये अः स्थाने ओकारः भवति। यथा कुतः धन अत्र कुतोऽत्र। हितः धन अपि हितोऽपि। सः धन अस्माकं सोऽस्माकं। पृष्ठ संख्या 18। अस्मिन् पृष्ठे 5 स्तम्भाः सन्ति। प्रथमस्तम्भस्य शीर्षकम् अस्ति लट् लकार क्रिया। द्वितीयस्तम्भः प्रकृति प्रत्ययविभागः। तृतीयस्तम्भः ल्यबन्तरूपम्। चतुर्थस्तम्भः विवरणार्थः। पञ्चस्तम्भः ल्यप् प्रत्यय पदघटितानि वाक्यानि। अधः प्रदत्तानि ल्यप् प्रत्ययान्तानि पदानि ध्यानेन पठत अवगच्छत च। आगच्छति। आ धन गम धन ल्यप्। आगत्य आगम्य आगमनं कृत्वा।
छात्रः विद्यालयम् आगत्य संस्कृतं पठति। आनयति। आ धन नी धन ल्यप् आनीय आनयनं कृत्वा। सः ग्रन्थालयात् ग्रन्थम् आनीय पठति। उत्तिष्ठति। उत् धन स्थ धन ल्यप् उत्थाय उत्थानं कृत्वा। सुरेशः प्रातः उत्थाय मातापितरौ नमति। प्रणमति। प्र धन नम धन ल्यप् प्रणम्य प्रणत्य प्रणामं कृत्वा। शिष्यः गुरुं प्रणम्य ग्रन्थं पठति। उपकरोति। उप धन क्री धन ल्यप् उपकृत्य उपकारं कृत्वा। सज्जनः दुःखितजनान् उपकृत्य मोदते। निर्दिशति। निर् धन दिश धन ल्यप् निर्दिश्य निर्देशं कृत्वा। अध्यापकः चित्रं निर्दिश्य पाठयति। निश्चिनोति। निस् धन ची धन ल्यप् निश्चित्य निश्चयं कृत्वा। छात्रः ध्येयं निश्चित्य अध्ययनं करोति। विस्मरति। वि धन स्मृ धन ल्यप् विस्मृत्य विस्मरणं कृत्वा। अहं पुस्तकं विस्मृत्य आगतवान्। परिष्करोति। परि धन क्री धन ल्यप् परिष्कृत्य परिष्कारं कृत्वा। छात्रः व्याकरणेन भाषां परिष्कृत्य वदति। आरभते। आ धन रभ धन ल्यप् आरभ्य आरम्भं कृत्वा। श्वः आरभ्य अहं योगासनानि करिष्यामि। स्वीकरोति। स्वी धन क्री धन ल्यप् स्वीकृत्य स्वीकारं कृत्वा। माता वस्तूनि स्वीकृत्य आगच्छति। विलिखति। वि धन लिख धन ल्यप् विलिख्य लेखनं कृत्वा। शिक्षकः सुधाखण्डेन श्लोकं विलिख्य पाठयति। प्रक्षालयति। प्र धन क्षल कोष्ठकमध्ये क्षाली ल्यप् प्रक्षाल्य प्रक्षालनं कृत्वा। माता वस्त्रं प्रक्षाल्य आपणं गच्छति। अपकरोति। अप धन क्री धन ल्यप् अपकृत्य अपकारं कृत्वा। दुर्जनः सज्जनम् अपकृत्य गच्छति। पृष्ठसङ्ख्या 19। अवलोकते। अव धन लोक धन ल्यप् अवलोक्य अवलोकनं कृत्वा। कपोताः तण्डुलान् अवलोक्य आनन्दन्ति। आशङ्कते। आ धन शकी धन ल्यप् आशङ्क्य आशङ्कां कृत्वा। मनुष्यः निन्दितकर्मणि पापम् आशङ्क्य सत्कर्म कुरुते। विकीरति। वि धन क्री धन ल्यप् विकीर्य विकरणं कृत्वा। व्याधः तण्डुलकणान् विकीर्य जालं विस्तारयति। अवतरति। अव धन त्रि धन ल्यप्
अवतीर्य अवतरणं कृत्वा कपोताः भूमौ अवतीर्य तण्डुलान् भक्षयन्ति विस्तृणाति वि धन स्त्री धन ल्यप विस्तीर्य विस्तृतं कृत्वा व्याधः जालं विस्तीर्य प्रच्छन्नो भूत्वा स्थितः अवलम्बते अव धन लम्ब धन ल्यप अवलम्ब्य अवलम्बनं कृत्वा मर्कटः वृक्षशाखाम् अवलम्ब्य शयनं करोति निर्माति निर् धन मा धन ल्यप निर्माय निर्माणं कृत्वा भक्तः मन्दिरं निर्माय देवम् अर्चति अभ्यासात् जायते सिद्धिः प्रथमः प्रश्नः अधोलिखितानां प्रश्नानाम् एकपदेन उत्तरं लिखत क मित्राणि ग्रीष्मावकाशे कुत्र गच्छन्ति ख सर्वत्र कः प्रसृतः ग कः सर्वान् प्रेरयन् अवदत् घ कः हितोपदेशस्य कथां श्रावयति ङ कपोतराजस्य नाम किं च व्याधः कान् विकीर्य जालं प्रसारितवान् छ विपत्काले विस्मयः कस्य लक्षणं ज चित्रग्रीवस्य मित्रं हिरण्यकः कुत्र निवसति झ चित्रग्रीवः हिरण्यकं कथं सम्बोधयति य पूर्वं केषां पाशान् छिनत्तु इति चित्रग्रीवः वदति द्वितीयः प्रश्नः पूर्णवाक्येन उत्तरं लिखत क यदा केदारक्षेत्रम् आरोहन्तः आसन् किम् अभवत् रिक्तस्थानं ख सर्वे उच्चस्वरेण किं प्रार्थयन्त रिक्तस्थानं ग असम्भवं कार्यं कथं कर्तुं शक्यते इति नायकः उक्तवान् रिक्तस्थानं पृष्ठसङ्ख्या 20 घ निर्जने वने तण्डुलकणान् दृष्ट्वा चित्रग्रीवः किं निरूपयति रिक्तस्थानं ङ किं नीतिवचनं प्रसिद्धं रिक्तस्थानं च व्याधात् रक्षां प्राप्तुं चित्रग्रीवः कम् आदेशं दत्तवान् रिक्तस्थानं छ हिरण्यकः किमर्थं तूष्णीं स्थितः रिक्तस्थानं ज पुलकितः हिरण्यकः चित्रग्रीवं कथं प्रशंसति रिक्तस्थानं झ कपोताः कथम् आत्मरक्षणं कृतवन्तः रिक्तस्थानं य नायकस्य प्रेरकवचनैः सर्वेपि किम् अकुर्वन् रिक्तस्थानं तृतीयः प्रश्नः अधोलिखितानि वाक्यानि पठित्वा ल्यप् प्रत्ययान्तेषु परिवर्तयत क छात्रः कक्षां प्रविशति संस्कृतं पठति अत्र अस्य प्रश्नस्य उत्तरं लिखितम् छात्रः कक्षां प्रविश्य संस्कृतं पठति ख भक्तः मन्दिरम् आगच्छति पूजां करोति रिक्तस्थानं ग माता भोजनं निर्माति पुत्राय ददाति रिक्तस्थानं घ सुरेशः प्रातः उत्तिष्ठति देवं नमति रिक्तस्थानं ङ रमा पुस्तकं स्वीकरोति विद्यालयं गच्छति रिक्तस्थानं च अहं गृहम् आगच्छामि भोजनं करोमि रिक्तस्थानं छ तण्डुलकणान् विकीरति जालं विस्तारयति रिक्तस्थानं ज व्याधः तण्डुलकणान् अवलोकते भूमौ अवतरति रिक्तस्थानं चतुर्थः प्रश्नः
उदाहरणानुसारम् उपसर्गयोजनेन त्वा-स्थाने ल्यप् प्रत्ययस्य प्रयोगं कृत्वा पदानि परिवर्तयत। प्रयोगं कृत्वा पदानि परिवर्तयत। अत्र एका पट्टिका अस्ति। पट्टिकायाम् उपसर्गाः सन्ति। सम्, आ, उप, उत्, वि, प्र। क छात्रः गृहं गत्वा भोजनं करोति। अत्र दक्षिणभागे अस्य प्रश्नस्य उत्तरं लिखितम्। छात्रः गृहम् आगत्य कोष्ठकमध्ये आ धन् गम् धन् ल्यप् भोजनं करोति। ख माता वस्त्राणि क्षालयित्वा पचति। रिक्तस्थानम्। ग शिक्षकः श्लोकं लिखित्वा पाठयति। रिक्तस्थानम्। घ रमा स्थित्वा गीतं गायति। रिक्तस्थानम्। गो शिष्यः सर्वदा गुरुं नत्वा पठति। रिक्तस्थानम्। च लेखकः आलोचनं कृत्वा लिखति। रिक्तस्थानम्। पृष्ठसङ्ख्या 21। पञ्चमः प्रश्नः। पाठे प्रयुक्तेन उपयुक्तपदेन रिक्तस्थानं पूरयत। क सर्वैः एकचित्तभूय रिक्तस्थानम् उड्डीयताम्। ख जालापहारकान् तान् रिक्तस्थानं पश्चात् अधावत्। ग अस्माकं मित्रं रिक्तस्थानं नाम मूषकराजः गण्डकीतीरे चित्रवने निवसति। घ हिरण्यकः कपोतानां रिक्तस्थानं चकितूष्णीं स्थितः। ग यतो हि विपत्काले रिक्तस्थानम् एव कापुरुषलक्षणम्। षष्ठः प्रश्नः। पाठे प्रयुक्तेन ल्यप् प्रत्ययान्तपदेन सह उपयुक्तं पदं योजयत। वामभागे क विकीर्य, ख विस्तीर्य, ग अवतीर्य, घ अवलोक्य, ग एकचित्तीभूय, च प्रत्यभिज्ञाय। दक्षिणभागे जालं जालापहारकान् उड्डीयताम् तद्वचनं भूमौ तण्डुलकणान्। अस्मिन् पृष्ठे मध्ये दक्षिणभागे 4 कपोताः उड्डीयन्ते। सप्तमः प्रश्नः। समासयुक्तपदेन रिक्तस्थानं पूरयत। क गण्डक्याः तीरं गण्डकीतीरं तस्मिन् गण्डकीतीरे। ख तण्डुलानां कणाः रिक्तस्थानं तान् रिक्तस्थानं। ग जालस्य अपहारकाः रिक्तस्थानं तान् रिक्तस्थानं। घ अवपाताद्भयं रिक्तस्थानं तस्मात् रिक्तस्थानं। ग कापुरुषाणां लक्षणं रिक्तस्थानं तस्मिन् रिक्तस्थानम्। अष्टमः प्रश्नः। सार्थकपदं ज्ञात्वा सन्धिविच्छेदं कुरुत। क इत्याकर्ण्य इति धन् आकर्ण्य। ख चित्रग्रीवो अवदत् चित्रग्रीवः धन् अवदत्। ग बालकोऽत्र रिक्तस्थानं धन् रिक्तस्थानं। घ धैर्यं मथाभ्युदय रिक्तस्थानं धन् रिक्तस्थानं धन् रिक्तस्थानं। ग भोजनेप्य प्रवर्तनं रिक्तस्थानं धन् रिक्तस्थानं धन् रिक्तस्थानम्।
पृष्ठसङ्ख्या 22 च नमस्ते रिक्तस्थानं धन रिक्तस्थानं छ उपायश्चिन्तनीयः रिक्तस्थानं धन रिक्तस्थानं ज व्याधस्तत्र रिक्तस्थानं धन रिक्तस्थानं छ हिरण्यकोऽप्याः रिक्तस्थानं धन रिक्तस्थानं धन रिक्तस्थानं य मूषकराजो गण्डकीतीरे रिक्तस्थानं धन रिक्तस्थानं धन रिक्तस्थानं ट अतस्त्वां रिक्तस्थानं धन रिक्तस्थानं ठ कश्चित् रिक्तस्थानं धन रिक्तस्थानं योग्यता विस्तरः ग्रन्थपरिचयः प्रस्तुतः पाठः हितोपदेश ग्रन्थस्य मित्रलाभ प्रकरणात् स्वीकृतः। अस्य ग्रन्थस्य लेखकः पंडितः नारायण शर्मा अस्ति। अस्मिन् ग्रन्थे मूल्ययुक्तानां नीतियुक्तानां च वचनानां सुभाषितानां कथानां च संग्रहः अस्ति। अतः अयं ग्रन्थः संस्कृतसाहित्ये अत्यन्तं समाद्रियते। अस्मिन् ग्रन्थे 4 प्रकरणानि सन्ति। प्रथमः मित्रलाभः, द्वितीयः सुहृद्भेदः, तृतीयः विग्रहः, चतुर्थः सन्धि इति। अस्य अध्ययनेन छात्रः नीतिविद्यायां संस्कृतभाषायां च निपुणो भवति। अत्र पीतपट्टिकायाम् एकः श्लोकः अस्ति। अल्पानामपि वस्तूनां संहतिकार्यसाधिका त्रिनैर्गुणत्वम् आपन्नैर्बध्यन्ते मत्तदन्तिनः। एषः श्लोकः हितोपदेशस्य प्रथमप्रकरणस्य 36 श्लोकः अस्ति। पदच्छेदः अल्पानाम् अपि वस्तूनां संहति कार्यसाधिका त्रिणैः गुणत्वम् आपन्नैः बध्यन्ते मत्तदन्तिनः। अन्वयः अल्पानामपि वस्तूनां संहति कार्यसाधिका गुणत्वम् आपन्नैः त्रिणैः मत्तदन्तिनः बध्यन्ते। भावार्थः स्वल्पानां निर्बलानामपि वस्तूनां संहति अर्थात संघः समुदायः लक्ष्यसिद्धौ सहायिका भवति। यथा घाससमूहेन निर्मितरज्जुद्वारा गजेन्द्रा अपि बद्धा भवन्ति। अत्र पीतपट्टिकायाम् एकः अन्यः श्लोकः अस्ति। विपतिधैर्यं मथाभ्युदये क्षमा सदसि वाक्पटुता युधि विक्रमः यशसि चाभिरुचिर्व्यसनं श्रुतौ प्रकृति सिद्धमिदं हि महात्मनाम्। एषः श्लोकः हितोपदेशस्य प्रथमप्रकरणस्य 32 श्लोकः अस्ति। पृष्ठसङ्ख्या 23 पदच्छेदः विपदि धैर्यम् अथ अभ्युदय क्षमा सदसि वाक्पटुता युधि विक्रमः यशसि च अभिरुचिः व्यसनं श्रुतौ प्रकृतिसिद्धम् इदं हि महात्मनाम्। अन्वयः अथ विपदि धैर्यम् अभ्युदय क्षमा सदसि वाक्पटुता युधि विक्रमः यशसि अभिरुचिः श्रुतौ व्यसनं च इदं हि महात्मनां प्रकृतिसिद्धिं भवति। भावार्थः महापुरुषाणाम् एतत् आचरणं
भावसिद्धिमेव भवति। यत् किमपि भवेत् ते विपत्काले धैर्यम् अवलम्ब्य समस्यापरिहारविषये प्रयत्नं कुर्वन्ति। सम्पत्तौ उन्नतौ च ते सर्वान् उपकुर्वन्ति। सभायां ते कौशलेन भाषणं कुर्वन्ति। युद्धे ते पराक्रमं शौर्यं च दर्शयन्ति। यशोविषये ते अभिरुचिं प्रदर्शयन्ति। शास्त्रविषये च ते अनुरागं प्रकटयन्ति। परियोजनाकार्यं प्रथमः पाठात् अधोलिखितानां क्रियापदानां प्रयोगकौशलं ज्ञात्वा तत्समानानि अन्यानि वाक्यानि रचयत। अत्र एका पीतपट्टिका अस्ति। पट्टिकायां क्रियापदानि सन्ति। तिरस्कुर्वन्ति, क्रियतां, निवसति, आह, छेत्स्यति, सम्भाषसे, अब्रवीत्, उपसर्पति, युज्यते। यथा तिरस्कुर्वन्ति। दुर्जनाः सज्जनं तिरस्कुर्वन्ति। क रिक्तस्थानं, ख रिक्तस्थानं, ग रिक्तस्थानं, घ रिक्तस्थानं, ग रिक्तस्थानं, च रिक्तस्थानं, छ रिक्तस्थानं, ज रिक्तस्थानं। द्वितीयः अनया कथया वयं स्वजीवने कां शिक्षां स्वीकर्तुं शक्नुमः इति अधिकृत्य कक्षायां परिचर्चां कुर्वन्तु। इति द्वितीयः पाठः समाप्तः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः सरस्वतीमिश्रा, ध्वन्याङ्कनं मञ्जुकुमारी, निर्माणसहयोगः विनीतकुमार शर्मा, निर्देशनं तथा निर्माणं विमलेश चौधरी, एवं च प्रस्तुतिः CIET NCERT नवदेहली, भारतम्।